ओम नमः शिवाय। जब साधारण पूजा से संकट न जाए, जब कुल में संतति, सुख और शांति रुक जाए, और जब बार बार बाधाएं जीवन को घेर लें, तब समझ लो अब समय है 10 महाविद्याओं की गुप्त शक्ति को पुकारने का। गुप्त नवरात्रि के इस विशेष अवसर पर सुनिए 10 महाविद्या रक्षा कवच, वो दिव्य रक्षा सूत्र जो दशों दिशाओं से भक्त की रक्षा करता है। अथ श्री 10 महाविद्या रक्षा कवचम। कालीं च विद्यां विस्मरामि, शमिताशेष दुर्गतिं। भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम। तारिणीं तारकां देवीं त्रिविधं तापहारिणीं। स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा। षोडशीं शुभदां देवीं कामराजसुन्दरीं। त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात्। भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं। यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा। छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं। दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः। भैरवीं भैरवरता तेजस्विन्यतिभीषणां। शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा। धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं। दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां। बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं। स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः। मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं। सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां। कमलात्मिकाम् अम्बां श्री विद्यां च परमेश्वरीं। सर्वसौभाग्यजननीं पातु मां परमेश्वरी। 10 महाविद्याः सर्वाः या रक्षन्ति भक्तकान्। तासां नामस्मृतिं कृत्वा लभते सम्पदां निधिं। कवचं 10 विद्यायाः गुह्यं दिव्यमनोत्तमं। यः पठे श्रद्धया नित्यं स याति परमां गतिं। कालीं च विद्यां विस्मरामि, शमिताशेषदुर्गतिं। भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम। तारिणीं तारकां देवीं त्रिविधं तापहारिणीं। स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा। षोडशीं शुभदां देवीं कामराजसुन्दरीं। त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात्। भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं। यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा। छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं। दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः। भैरवीं भैरवरता तेजस्विन्यतिभीषणां। शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा। धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं। दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां। बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं। स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः। मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं। सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां।
कमलात्मिकाम् अम्बां श्री विद्यां च परमेश्वरीं सर्वसौभाग्यजननीं पातु मां परमेश्वरी। दशमहाविद्याः सर्वाः या रक्षन्ति भक्तकान् तासां नाम स्मृतिं कृत्वा लभते सम्पदां निधिं। कवचं दशविद्यायाः गुह्यं दिव्यमनोत्तमं यः पठे श्रद्धया नित्यं स याति परमां गतिं। कालीं च विद्यां विस्मरामि शमिताशेषदुर्गतिं भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम। तारिणीं तारकां देवीं त्रिविधं तापहारिणीं स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा। षोडशीं शुभदां देवीं कामराजसुन्दरीं त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात्। भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा। छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः। भैरवीं भैरवरता तेजस्विन्यतिभीषणां शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा। धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां। बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः। मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां। कमलात्मिकाम् अम्बां श्री विद्यां च परमेश्वरीं सर्वसौभाग्यजननीं पातु मां परमेश्वरी। दशमहाविद्याः सर्वाः या रक्षन्ति भक्तकान् तासां नाम स्मृतिं कृत्वा लभते सम्पदां निधिं। कवचं दशविद्यायाः गुह्यं दिव्यमनोत्तमं यः पठे श्रद्धया नित्यं स याति परमां गतिं। कालीं च विद्यां विस्मरामि शमिताशेषदुर्गतिं भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम। तारिणीं तारकां देवीं त्रिविधं तापहारिणीं स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा। षोडशीं शुभदां देवीं कामराजसुन्दरीं त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात्। भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा। छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः। भैरवीं भैरवरता तेजस्विन्यतिभीषणां शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा। धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां। बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः। मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां। कमलात्मिकाम् अम्बां श्री विद्यां च परमेश्वरीं
सर्वसौभाग्यजननीं पातु मां परमेश्वरी। दशमहाविद्याः सर्वाः या रक्षन्ति भक्तकान् तासां नामस्मृतिं कृत्वा लभते सम्पदां निधिं। कवचं दशविद्यायाः गुह्यं दिव्यमनोत्तमं यः पठे श्रद्धया नित्यं स याति परमां गतिं। कालीं च विद्यां विस्मरामि शमिताशेषदुर्गतिं भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम। तारिणीं तारकां देवीं त्रिविधं तापहारिणीं स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा। षोडशीं शुभदां देवीं कामराजसुन्दरीं त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात्। भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा। छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः। भैरवीं भैरवरता तेजस्विन्यतिभीषणां शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा। धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां। बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः। मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां। कमलात्मिकाम् अम्बां श्रीविद्यां च परमेश्वरीं सर्वसौभाग्यजननीं पातु मां परमेश्वरी। दशमहाविद्याः सर्वाः या रक्षन्ति भक्तकान् तासां नामस्मृतिं कृत्वा लभते सम्पदां निधिं। कवचं दशविद्यायाः गुह्यं दिव्यमनोत्तमं यः पठे श्रद्धया नित्यं स याति परमां गतिं। कालीं च विद्यां विस्मरामि शमिताशेषदुर्गतिं भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम। तारिणीं तारकां देवीं त्रिविधं तापहारिणीं स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा। षोडशीं शुभदां देवीं कामराजसुन्दरीं त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात्। भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा। छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः। भैरवीं भैरवरता तेजस्विन्यतिभीषणां शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा। धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां। बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः। मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां। कमलात्मिकाम् अम्बां श्रीविद्यां च परमेश्वरीं सर्वसौभाग्यजननीं पातु मां परमेश्वरी।
दशमहाविद्याः सर्वाः या रक्षन्ति भक्तकान् तासां नाम स्मृतिं कृत्वा लभते सम्पदां निधिं कवचं दशविद्यायाः गुह्यं दिव्यमनोत्तमं यः पठे श्रद्धया नित्यं स याति परमां गतिं कालीं च विद्यां विस्मरामि शमिताशेषदुर्गतिं भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम तारिणीं तारकां देवीं त्रिविधं तापहारिणीं स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा षोडशीं शुभदां देवीं कामराजसुन्दरीं त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात् भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः भैरवीं भैरवरता तेजस्विन्यतिभीषणां शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां कमलात्मिकां अम्बां श्रीविद्यां च परमेश्वरीं सर्वसौभाग्यजननीं पातु मां परमेश्वरी दशमहाविद्याः सर्वाः या रक्षन्ति भक्तकान् तासां नाम स्मृतिं कृत्वा लभते सम्पदां निधिं कवचं दशविद्यायाः गुह्यं दिव्यमनोत्तमं यः पठे श्रद्धया नित्यं स याति परमां गतिं कालीं च विद्यां विस्मरामि शमिताशेषदुर्गतिं भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम तारिणीं तारकां देवीं त्रिविधं तापहारिणीं स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा षोडशीं शुभदां देवीं कामराजसुन्दरीं त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात् भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः भैरवीं भैरवरता तेजस्विन्यतिभीषणां शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां कमलात्मिकां अम्बां श्रीविद्यां च परमेश्वरीं सर्वसौभाग्यजननीं पातु मां परमेश्वरी दशमहाविद्याः सर्वाः या रक्षन्ति भक्तकान्
तासां नाम स्मृतिं कृत्वा लभते सम्पदां निधिं कवचं दशविद्यायाः गुह्यं दिव्यमनोत्तमं यः पठे श्रद्धया नित्यं स याति परमां गतिं कालीं च विद्यां विस्मरामि शमिताशेषदुर्गतिं भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम तारिणीं तारकां देवीं त्रिविधं तापहारिणीं स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा षोडशीं शुभदां देवीं कामराजसुन्दरीं त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात् भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः भैरवीं भैरवरता तेजस्विन्यतिभीषणां शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां कमलात्मिकाम् अम्बां श्रीविद्यां च परमेश्वरीं सर्वसौभाग्यजननीं पातु मां परमेश्वरी दशमहाविद्याः सर्वाः या रक्षन्ति भक्तकान् तासां नाम स्मृतिं कृत्वा लभते सम्पदां निधिं कवचं दशविद्यायाः गुह्यं दिव्यमनोत्तमं यः पठे श्रद्धया नित्यं स याति परमां गतिं कालीं च विद्यां विस्मरामि शमिताशेषदुर्गतिं भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम तारिणीं तारकां देवीं त्रिविधं तापहारिणीं स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा षोडशीं शुभदां देवीं कामराजसुन्दरीं त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात् भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः भैरवीं भैरवरता तेजस्विन्यतिभीषणां शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां कमलात्मिकाम् अम्बां श्रीविद्यां च परमेश्वरीं सर्वसौभाग्यजननीं पातु मां परमेश्वरी दशमहाविद्याः सर्वाः या रक्षन्ति भक्तकान् तासां नाम स्मृतिं कृत्वा लभते सम्पदां निधिं
कवचं दशविद्यायाः गुह्यं दिव्यमनोत्तमं यः पठेत् श्रद्धया नित्यं स याति परमां गतिं। कालीं च विद्यां विस्मरामि शमिताशेषदुर्गतिं भयं नश्यति तत्क्षणात् यत्र सा सन्निधौ मम। तारिणीं तारकां देवीं त्रिविधं तापहारिणीं स्मृतमात्रेण या नित्यं पातु मां सर्वतः सदा। षोडशीं शुभदां देवीं कामराजसुन्दरीं त्रैलोक्यजननीं दिव्यां भावयाम्यहमादरात्। भुवनेश्वरीं महाशक्तिं जगदाधाररूपिणीं यस्यां लीनं जगत्सर्वं पातु मां सङ्कटात् सदा। छिन्नमस्तां भयानां च देवीं रक्तप्रियां गतिं दृष्टिमात्रेण या देवीं पातु मां कण्ठदेशतः। भैरवीं भैरवरता तेजस्विन्यतिभीषणां शत्रुनाशकरीं देवीं रक्ष मां सर्वतः सदा। धूम्रां धूमावृतां देवीं योगिनीं कालरूपिणीं दग्धासुरां महाविद्यां स्मरामि भक्तवत्सलां। बगलां सर्वविद्याढ्यां वाक्सिद्धिप्रदायिनीं स्तम्भनादिकरीं देवीं स्मरेद्वयसनेषु यः। मातङ्गीं वरदां देवीं सौन्दर्यसाररूपिणीं सर्वारिष्टविनाशाय स्मरामि हरिदम्बिकां। कमलात्मिकाम् अम्बां श्रीविद्यां च परमेश्वरीं सर्वसौभाग्यजननीं पातु मां परमेश्वरी। दशमहाविद्याः सर्वाः या रक्षन्ति भक्तकान् तासां नामस्मृतिं कृत्वा लभते सम्पदां निधिं। कवचं दशविद्यायाः गुह्यं दिव्यमनोत्तमं यः पठेत् श्रद्धया नित्यं स याति परमां गतिं। श्रीदशमहाविद्यारक्षाकवचं श्रीदशमहाविद्यादेव्यार्पणमस्तु।